गणपते स्तोत्रं। देव्योवाच नमामि देवं सकलार्थदं तं सुवर्णवर्णं भुजगोपवीतं गजाननं भास्करमेकदन्तं लम्बोदरं वारिभवासनं च केयूरिनं हारकिरीटजुष्टं चतुर्भुजं पाशवराभयानि शृणी च हस्तं गणपं त्रिनेत्रं सचामरस्त्रियुगलेन युक्तं षडक्षरात्मानमनल्पभूषं मुनीश्वरै भार्गवपूर्वकैश्च संसेवितं देवमनाथकल्पं रूपं मनोज्ञं शरणं प्रपद्ये। वेदान्तवेद्यं जगतामधीशं देवादिवन्द्यं सुकृतैकगम्यं स्तम्भेरमास्यं ननु चन्द्रचूडं विनायकं तं शरणं प्रपद्ये। भवाक्यदावानलदह्यमानं भक्तं स्वकीयं परिषिञ्चते यः गण्डस्रुताम्भोभिरनन्यतुल्यं वन्दे गणेशं च तमोरिनेत्रं शिवस्य मौलावलोक्य चन्द्रं शुशुण्डया मुक्ततया स्वकीयं भग्नं विषाणं परिभाव्य चित्ते आकृष्टचन्द्रो गणपोऽवतान्नः पितुर्जटाजूटतटै सदैव भागीरथी तत्र कुतूहलेन विहर्तुकामः समहित्रपुत्र्या निवारितः पातु सदा गजास्यः लम्बोदरो देवकुमारसङ्गैः क्रीडन् कुमारं जितवान् निजेन करेण चोत्तोल्य ननर्तरम्यं दन्तावलास्यो भयतः सपायात् आगत्य योच्चैर्हरिणाभिपद्मं ददर्श तत्राशु करेण तच्च उद्धर्तुमिच्छन् विधिवादवाक्यं मुमोच भूत्वा चतुरो गणेशः निरन्तरं संस्कृतदानपट्टे लग्नां तु गुञ्जद्भ्रमरावलीं वै तं श्रोत्रतालैरपसारयन्तं स्मरेदद्गजास्यं निजहृत्सरोजे विश्वेशमौलिस्थितजह्नुकन्या जलं गृहीत्वा निजपुष्करेण हरं सलीलं पितरं स्वकीयं प्रपूजयन् हस्तिमुखसपायात् स्तम्भेरमास्यं गुसृडाङ्गरागं सिन्दूरपूरारुणकान्तकुम्भं चन्दनाश्लीष्टकरं गणेशं ध्यायेत् स्वचित्ते सकलेष्टदं तं सभीष्णमातुर्निजपुष्करेण जलं समादाय कुचौ स्वमातुः प्रक्षालयामास षडास्य पीतौ स्वार्थं मुदेसौ कलभाननोऽस्तु सिञ्चामनागं शिशुभावमाप्तं केनापि सत्कारणतो धरित्र्यां वक्तारमाद्यं नियमादिकानां लोकैकवन्द्यं प्रणमामि विघ्नम् आलिङ्गितं चारुरुचा मृगाक्ष्य सम्भोगलोलं मदविह्वलाङ्गं विघ्नौघविध्वंसनसक्तमेकं नमामि कान्तं द्विरदाननं तं हेरम्ब उद्यद्रविकोटिकान्तः पञ्चाननेनापि विचुम्बितास्यः मुनीन् सुरान् भक्तजनाश्च सर्वान् स पातु रथ्यासु सदा गजास्याः
द्वैपायनोक्तानि सनिश्चयेन स्वदन्तकोट्या निखिलं लिखित्वा दन्तं पुराणं शुभमिन्दुमौलिस्त पोभिरुग्रं मनसा स्मरामि क्रीडातटान्ते जलधा विभास्ये वेलाजले लम्बवति प्रभीतः विचिन्त्य कस्येति सुरास्तदा तं विश्वेश्वरं वाग्भिरभिष्टुवन्ति वाचां निमित्तं स निमित्तमाद्यं पदं त्रिलोक्यामददस्तुतीनां सर्वैश्च वन्द्यं न च तस्य वन्द्यः स्थाणो परं रूपमसौ सपायात् इमां स्तुतिं यः पठतीह भक्त्या समाहितप्रीतिरतीव शुद्धः संसेव्यते चेन्दिरया नितान्तं दारिद्र्यसङ्गं स विदारयेन्नः इति श्रीरुद्रयामलतन्त्रे हरगौरीसंवादे उच्छिष्टगणेशस्तोत्रं समाप्तम्।